मेघालय नागालैंडयोः अद्य प्रचण्ड प्रचारः। प्रधानमन्त्री श्री नरेन्द्र मोदी राज्यद्वये अपि जनसभाः सम्बोधयिष्यति। शिलांगे पथप्रदर्शनी चापि आयोजयिष्यते। अन्यानि दलानि अपि सजवं प्रचारं समाचरन्ति। अद्य मध्यप्रदेशस्य सतना जनपदं गमिष्यति गृहमन्त्री अमित शाह। सबरीमातुः जयन्तीम् आलक्ष्य आयोक्ष्यमाणे कोल जनजाति सम्मेलने सम्मिलितः भविष्यति श्री शाह। बेंगलुरु नगरे G20 समूहस्य वित्तमन्त्रिणां केन्द्रीय बैंक प्रमुखाणाम् उपवेशनम् अद्य विधास्यते। वित्तमन्त्री पदासीना निर्मला सीतारमणवर्या करिष्यति अध्यक्षताम्। खजुराहो-स्थले तावत् G20 सांस्कृतिक कार्य समूहस्य मन्त्रणायाम् अद्यापि सत्रेषु महत्वपूर्णा चर्चा भविष्यति। भारतस्य नियन्त्रक महालेखा परीक्षकः गिरीश चन्द्र मुर्मुः आगामि 4 वर्षेभ्यः अन्ताराष्ट्रिय श्रम संघटनस्य वैदेशिक लेखा परीक्षकत्वेन चितः जातः। रूस यूक्रेन संघर्षस्य 1 वर्षपूर्तिः। संयुक्त राष्ट्र महासभायां पारितः गतः शान्ति प्रस्तावः। रूसेन यूक्रेन देशेन समं शत्रुत्वं समापयितुम् अथ यूक्रेन देशात् स्वीय सेनायाः प्रत्यावर्तनस्य कृतम् आह्वानम्। महिला 20x20 विश्वचषकस्य उपान्त्यचक्रीये द्वन्द्वे ऑस्ट्रेलिया दलेन भारतं 5 धावनाङ्कैः पराभूतम्। अद्य इंग्लैंडं दक्षिणाफ्रिका दलं चान्तरा खेलिष्यते द्वितीया प्रतियोगिता। अपि च युवा लक्ष्यभेदकः अनीश भानवाला काहिरायाम् ISSF विश्वचषके इतिहासं रचितवान्। 25 मीटर रैपिड फायर पिस्टल इति स्पर्धायां तेन अर्जितं कांस्य पदकम्। अभिवादये, अहमस्मि मुकुलः द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। मेघालय नागालैंड विधानसभा निर्वाचनाय प्रचाराभियानं सजवं विधीयमानम् अस्ति। सर्वाणि प्रमुख राजनैतिक दलानि मतदातॄन् स्वदलपक्षे समर्थनाय प्रयतमानानि सन्ति। भाजपा दलस्य वरिष्ठः नेता अथ प्रधानमन्त्री श्री नरेन्द्र मोदी अद्य मेघालय नागालैंडयोः निर्वाचन प्रचारं करिष्यति। प्रधानमंत्री मोदी शिलांगे एकं पथ प्रदर्शनम् अपि करिष्यति। प्रधानमंत्री सर्वादौ तावत् नागालैंडस्य दीमापुरे नैर्वाचनिक जनसभां सम्बोधयिष्यति। ततः अनन्तरं स मेघालयस्य शिलांगे अथ तुरास्थले जनसभाः सम्बोधयिष्यति। मेघालय नागालैंडयोः फेब्रुवरी मासस्य 27 दिनाङ्के मतदानम् आयोजयिष्यते। तदनु मार्च मासस्य 2 दिनाङ्के मतगणना अनुष्ठास्यते। अवधेयं यत् भाजपा दलेन मेघालयस्य सर्वेषु 6 विधानसभासनेषु प्रत्याशिनः उद्घोषिताः सन्ति। केन्द्रीय गृह सहकारिता मंत्री अमित शाह अद्य मध्यप्रदेशं गमिष्यति। तत्र सः सबरीमातुः जन्म जयन्तीम् आलक्ष्य आयोजयिष्यमाणे कोल जनजाति महाकुंभ कार्यक्रमे सम्मिलितः भविष्यति। अमित शाह तत्र सतना नगरे नवनिर्मितं चिकित्सालयीयं महाविद्यालयं चापि उद्घाटयिष्यति। ध्येयं यत् कोल जनजातिः मध्यप्रदेशस्य 3या बृहत्तमा अनुसूचित जनजातिः अस्ति। मध्यप्रदेशे कोल जनजातेः प्रायः 10 लक्षतः अपि अधिक जनसंख्या मुख्य रूपेण रीवा, सतना, शहडोल, सीधी, पन्ना, सिंगरौली जनपदेषु मिलति। मध्यप्रदेशस्य जनजातीय गतस्य रिक्थस्य कोल जनजातेः महत्त्वं प्रतिपादयितुं सतना नगरे फेब्रुवरी मासस्य 24 दिनाङ्के कोल जनजाति महाकुंभः आयोज्यते। महाकुंभे अत्र केन्द्रीय गृहमन्त्री अमित शाह अथ मुख्यमंत्री शिवराज सिंह चौहानः उपस्थास्यतः। अत्र महाकुंभे कोल जनजातिः स्थानीय जनाः च अनेकैः उपहारैः सम्मानयिष्यन्ते। भारतस्य अध्यक्षतायां G20 देशानां वित्तमन्त्रिणां केन्द्रीय कोषागाराणाम् अध्यक्षाणां च मध्ये प्रथमोपवेशनम् अद्य प्रभृति बेंगलुरु नगरे आयोजयिष्यते। वित्तमन्त्री पदासीना निर्मला सीतारमणः, भारतीय रिजर्व बैंकस्य अध्यक्षः डॉ शक्तिकान्त दासः च संयुक्तरूपेण अस्य उपवेशनस्य अध्यक्षतां करिष्यतः। फेब्रुवरी मासस्य 25 दिनाङ्कं यावत् आयोज्यमाने अस्मिन् उपवेशने आहत्य 270 प्रतिनिधिमण्डलानि सम्मिलितानि भविष्यन्ति। उपवेशने वैश्विक अर्थव्यवस्था, वैश्विक स्वास्थ्य, अन्ताराष्ट्रिय कराधान संबद्ध विषयेषु चर्चा अपि भविष्यति।
G20 वित्त उपक्रमान्तर्गतं वित्तमन्त्रिणः केन्द्रीय कोषागार अध्यक्षस्य च मध्ये आयोक्ष्यमाणात् उपवेशनात् पूर्वं यः वित्तमन्त्री पदासीना निर्मला सीतारमणः बेंगलुरु नगरे डिजिटल पब्लिक इंफ्रास्ट्रक्चर इत्येतस्मिन् विषये आयोजितायाम् उच्चस्तरीय संगोष्ठ्यां सहभागितां कृतवती। संगोष्ठ्याम् इंडोनेशियायाः वित्तमन्त्रिणं डॉक्टर मुलानी इंद्रावतीम् इत्येताम् IMF इत्येतस्य प्रबन्ध निदेशकां क्रिस्टालोइना जॉर्जिवा इत्येताम् इन्फोसिस समवायस्य अध्यक्षं नंदन निलेकणी इत्येतं च समेत्य गणमान्य प्रतिनिधयः सहभागितां कृतवन्तः। निर्मला सीतारमणः स्वसंबोधने देशस्य जनानाम् आर्थिक परिवर्तने सशक्तिकरणे च UPI कोविन सदृशानां प्रकल्पानाम् उल्लेखं कृतवती। उच्चस्तरीय संगोष्ठ्यां समावेशी विकासे नवाचारे च गभीरा चर्चा सञ्जाता। संस्कृतिम् आधृत्य G20 कार्यसमूहस्य प्रथमोपवेशनं मध्यप्रदेशस्य खजुराहो क्षेत्रस्य महाराजा छत्रसाल कन्वेंशन सेंटर इत्येतस्मिन् केन्द्रे आयोजितम्। सामाजिक न्यायाधिकारिता मंत्री डॉक्टर वीरेन्द्र कुमारः संस्कृति राज्यमंत्री मीनाक्षी लेखी च सत्रं संबोधितवन्तौ। डॉक्टर वीरेन्द्र कुमारः प्रतिभागिनः संबोधयन् उक्तवान् संस्कृतिः समावेशी विकासस्य मार्गं निर्मितुं विभिन्न देशानां समुदायानां च मध्ये संबंध निर्माणस्य मंचः अस्ति। भारतीय संस्कृति के विभिन्न पहलू भी सामुदायिक जीवन शैली और सामूहिक निर्णय लेने की संकल्पना पर ही आधारित है। जैसा कि हम जानते हैं कि संस्कृति हमारी पहचान जो विश्व के समक्ष हमारे विचारों एवं हमारी प्रतिबद्धता व सक्षमता को दर्शाती है और भविष्य का मार्ग तैयार करती है। इसी भावना से ओतप्रोत होकर मुझे विश्वास है कि इस वर्ष G20 का यह मंच संस्कृति को और अधिक समृद्ध बनाने में महत्वपूर्ण भूमिका अदा करेगा। अस्मिन् अवसरे संस्कृति राज्यमंत्री मीनाक्षी लेखी उक्तवती यत् G20 समूहे संस्कृति कार्यसमूह देशानां मध्ये सेतोः कार्यं करोति तथा च एषः समूहः मानवीय प्रयासान् मानवतां च सांस्कृतिक दृष्ट्या पश्यति यतो हि संस्कृतिः अस्मान् सर्वान् संयोजयति। तया उक्तं यत् वसुधैव कुटुम्बकम् एका धरा एकः परिवारः एकं भविष्यम् एकात्म मानवतावादः च इत्येषा अवधारणा प्राक्तना अस्ति। One family and one future. Vasudhaiva Kutumbakam. The whole world is one big family. These are the Indian value systems. Two typical thoughts. One being Antyodaya, let no one be left behind. Because if we keep a few people behind, the world cannot progress. So we have to see equal distribution of resources. We have to see and work from the typical perspective of working together. विदेश मंत्री डॉक्टर एस जयशंकरः एशिया इकोनॉमिक डायलॉग इत्येतस्मिन् त्रिदिवसीय संवादे सम्मिलितः अभवत्। संवादस्य उद्घाटन सत्रे विदेश मंत्रिणः एस जयशंकरस्य भूटानस्य वित्तमन्त्रिणा ल्योनपो नामके सेरिंग इत्येतस्य मालदीवस्य वित्तमन्त्री इब्राहिम अमीर इत्येतस्य मध्ये च चर्चा जाता। स्वसंबोधने विदेश मंत्री डॉक्टर एस जयशंकरः भारतस्य UPI इत्येतं सिंगापुरस्य पे नाउ इत्येतं अन्तरा संजात संधिं महत्वपूर्णं ख्यापितवान्। What happened with Singapore was something very significant, but it's one step. This is a long, arduous road. You know, I know people. It's in our nature to define, in this respect, very ambitious objectives. That one day the dollar's there, and when will the rupee internationalize to our point? But what has the last year shown us? The last year has shown us that whenever the world is in trouble, the world heads towards the dollar. नियंत्रक महालेखा परीक्षकः गिरीश चंद्र मुर्मुः 24 वर्षतः आरभ्य 27 वर्षात्मकम् अवधिं यावत् जेनेवा स्थितस्य अन्ताराष्ट्रिय श्रम संघटनस्य वैदेशिक लेखा परीक्षकत्वेन चितः जातः। एषा नियुक्तिः नियंत्रक महालेखा परीक्षकस्य व्यावसायिकता उच्च मानक वैश्विक लेखा परीक्षकानुभवेभ्यः मान्यतां यच्छति अथ अन्ताराष्ट्रिय समुदाय मध्ये एतस्य सुदृढताम् उद्योतयति। संयुक्त राष्ट्र महासभा अद्य यूक्रेन देशे व्यापक न्याय संगत स्थायी शांति स्थापयितुम् आवश्यकता परं प्रस्तावं पारितवती।
अत्र रूसेन शत्रुत्वं समापयितुम् अथ यूक्रेन देशात् स्वीय सेनायाः प्रत्यावर्तनस्य आह्वानं कृतम् अस्ति। 1,40,100 सदस्यैः प्रस्तावपक्षे मतदानं कृतं। तत्रैव 7 सदस्याः प्रस्तावस्य विरोधं कृतवन्तः। भारतं समेत्य 32 सदस्याः अत्र मतदाने सहभागं नैव कृतवन्तः। 75तः अपि अधिकदेशानां विदेशमन्त्रिणः राजनयिकाः प्रकरणे अत्र 2 दिनं यावत् महासभां सम्बोधितवन्तः, यत्र अनेके नेतारः यूक्रेन देशस्य क्षेत्रीय अखण्डतायाः स्थापनपरं प्रस्तावं समर्थितवन्तः। संयुक्तराष्ट्रे भारतस्य स्थायी प्रतिनिधि रुचिरा कम्बोजः सभां सम्बोधयन्ती उक्तवती यत् भारतं यूक्रेनस्य स्थितिम् आलक्ष्य चिन्तितम् अस्ति। तथा उक्तं यत् संघर्षकारणेन तत्र अनेके जनाः निधनं गताः अथ लक्षाधिकाः गृहैः वियुक्ताः जाताः। अग्रे रुचिरा कम्बोजः उक्तवती यत् भारतं संयुक्तराष्ट्रस्य सिद्धान्तान् अनुपालयति अथ सर्वदैव संवादमाध्यमेन अथ कूटनीतिकरीत्या एव समाधानस्य वार्तां करोति। यूक्रेन देशस्य राष्ट्रपतिः व्लादिमीर जेलेन्स्की यूक्रेनस्य दक्षिणवर्ती स्थाने सैन्यस्थितिं महद् गभीरां प्रतिपादितवान्। तेन कथितं यत् रूसस्य सैन्यबलैः पुनरेकदा दक्षिणस्थे नगरे खेर्सोन इत्यत्र आक्रमणं कृतम्। व्लादिमीर जेलेन्स्की उक्तवान् यत् यूक्रेन सेना रूससेनां सनिर्भयं प्रत्युत्तरति। अत्रान्तरे यूक्रेन राष्ट्रपतिः एतत् अपि उक्तवान् यत् डोनेट्स्क लुहान्स्क स्थलयोः पूर्वीयं क्षेत्रं नियन्त्रयितुं रूससैनिकाः सततम् आक्रमणं कुर्वन्तः सन्ति, परम् अस्माकं सैनिकसमीपं प्रत्युत्तरार्थं सकलानि साधनानि उपलब्धानि सन्ति। महिला 20x20 विश्वचषकस्य प्रथमे उपान्त्यचक्रीये द्वन्द्वे ऑस्ट्रेलिया दलेन भारतं 5 धावनाङ्कैः पराभूतम् अथ ऑस्ट्रेलिया दलं प्रतियोगितायाः निर्णायकचक्रं प्रविष्टवत्। प्रथमं क्रीडता ऑस्ट्रेलिया दलेन 4 क्रीडकानां हानिपुरस्सरं 72,100 धावनाङ्काः अर्जिताः। प्रत्युत्तरे भारतेन तावत् 8 क्रीडकानां हानिपरं 67,100 धावनाङ्काः एव अर्जिताः। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।